ॐ अस्य श्रीविनायककवचस्य नारदऋषिः अनुष्टुप् छन्दः श्रीविनायकः देवता ह्रौं बीजं ह्रीं शक्तिः क्लौं कीलकं मम विघ्नोपशान्तये सर्वकार्यसिद्धये जपे विनियोगः ध्यानम् सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदलग्ननेत्रम् एकदन्तं चतुर्बाहुं वरेण्यं विघ्नेश्वरं सिद्धिविनायकं च कवचम् मूर्धानं पातु मे देवो विनायकः ललाटं पात सर्वज्ञो गजाननः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति घ्राणं पातु गजाननः मुखं पातु गजाधिपः जिह्वां पात सुरश्रेष्ठो ग्रीवां गजमुखः स्वयं भुजौ मे पातु भूदेवी पुत्रः सर्वार्थसिद्धिदः हृदयं पातु विघ्नेशः कुक्षिं पातु गणाधिपः नाभिं पातु गजाननः पृष्ठं पातु विनायकः जानुनी पातु मे शूर्पी जङ्घे पातु गजेश्वरः पादौ पातु सदा देवो लम्बोदर नमोऽस्तु ते फलश्रुति यः पठेत् कवचं दिव्यं सर्वविघ्ननिवारणं सः सर्वत्र जयं लभेत् धर्मार्थकाममोक्षदः ॐ अस्य श्रीविनायककवचस्य नारदऋषिः अनुष्टुप् छन्दः श्रीविनायकः देवता ह्रौं बीजं ह्रीं शक्तिः क्लौं कीलकं मम सर्वविघ्नोपशान्तये सर्वकार्यसिद्धये जपे विनियोगः ध्यानं सिन्दूरवर्णं द्विभुजं गजाननं लम्बोदरं पद्मदलग्ननेत्रं मूषिकवाहनं मोदकहस्तयुक्तं विघ्नेश्वरं सिद्धिविनायकं च कवचं मूर्ध्नि मे पातु विघ्नेशो ललाटे गजशेखरः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णश्रुतिवतु घ्राणं पातु गणाध्यक्षो वदनं पातु शङ्करः जिह्वां पातु गजाननः कण्ठं पातु विनायकः भुजौ पातु गजाधीशो करौ पातु गणेश्वरः हृदयं पातु विघ्नेशः कुक्षिं पातु गजाननः नाभिं पातु गणाध्यक्षो पृष्ठं पातु गजाननः कटिं पातु सदा शूर्पी जङ्घे पातु गजाननः जानुनी पातु विघ्नेशः गुल्फौ पातु गणाधिपः पादौ मे पातु लम्बोदरः सर्वाङ्गं विघ्ननायकः विस्तृतस्तुति एकदन्तं महाकायं चतुर्भुजं विनायकं सिन्दूरवर्णं शान्तं च सर्वविघ्नविनाशकं यस्मरेत् प्रातः उत्थाय विनायकं गणाधिपं तस्य सर्वाणि कार्याणि सिद्ध्यन्ति न संशयः यः पठेत् कवचं दिव्यं भक्तियुक्तो अन्यदुर्लभं सर्वविघ्नविनिर्मुक्तः सुखी भवति नित्यदा राजद्वारे सभामध्ये युद्धे रिपुसङ्कटे भयङ्करे महाघोरे सर्वत्र रक्षणं कुरु फलश्रुति कवचस्य पठनेन गृहस्थो धनसम्पदः विद्यार्थी लभते विद्यां साधकः परमं पदं गर्भिण्या शिशुरक्षा स्यात् रोगी रोगविवर्जितः सर्वत्र जयमाप्नोति सत्यं सत्यं न संशयः ॐ अस्य श्रीविनायककवचस्य नारदऋषिः अनुष्टुप् छन्दः श्रीविनायकः देवता ह्रौं बीजं ह्रीं शक्तिः क्लौं कीलकं मम सर्वविघ्नोपशान्तये सर्वकार्यसिद्धये जपे विनियोगः ध्यानं सिन्दूरवर्णं त्रिनयनं शूर्पकर्णं चतुर्भुजं पाशाङ्कुशधरं देवं लम्बोदर गजाननं मूषिकवाहनं वन्दे सिद्धिविघ्नविनाशकं मोदकप्रियहस्ताभ्यं भक्तानां कामदं प्रभुं कवचं मूर्ध्नि मे पातु विघ्नेशो ललाटे गजशेखरः नेत्रे पातु त्रिनेत्रश्च शूर्पकर्णश्रुतिवतु घ्राणं पातु गजाननः वक्त्रं पातु गणाधिपः जिह्वां पातु सदा शूर्पी कण्ठं पातु गणेश्वरः भुजौ पातु गजाधीशो करौ पातु गणेश्वरः हृदयं पातु विघ्नेशः कुक्षिं पातु गजाननः नाभिं पातु गणाध्यक्षो पृष्ठं पातु गजाननः कटिं पातु सदा शूर्पी जङ्घे पातु गजाननः जानुनी पातु विघ्नेशः गुल्फौ पातु गणाधिपः पादौ मे पातु लम्बोदरः सर्वाङ्गं विघ्ननायकः गणेशस्तुति त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देव विघ्नराजं महाकायं सुरसिद्धनमस्कृतं स्मरणेनेव सर्वेषां विघ्नान्नाशयते प्रभुः विशेषरक्षणप्रार्थना राजद्वारे सभामध्ये युद्धे रिपुसङ्कटे भयङ्करे महाघोरे सङ्कटे विघ्ननायकः स्मृतो मे विघ्नहर्ता च सर्वत्राभीष्टसिद्धिदाः सर्वशत्रुहरः पायाद्राग्नः सन्मुखमेव च वनं पथं गृहे क्षेत्रे सङ्कटे शत्रुसङ्गमे सदैव पातु मां देवो विघ्नराजो गणाधिपः
फलश्रुति यः पठेत् कवचं दिव्यं भक्तियुक्तोऽन्य दुर्लभं सर्वविघ्नविनिर्मुक्तः सुखी भवति नित्यदा विद्यार्थी लभते विद्यां व्यापारी लभते धनं दारलाभं च विन्द्यत् धर्मार्थकाममोक्षदं गर्भिण्या शिशुरक्षा स्यात् रोगी रोगविवर्जितः सर्वत्र जयमाप्नोति सत्यं सत्यं न संशयः ॐ अस्य श्रीविनायककवचस्य नारद ऋषिः अनुष्टुप् छन्दः श्रीविनायकः देवता रौं बीजं ह्रीं शक्तिः क्लौं कीलकं सर्वविघ्नोपशान्तये सर्वकार्यसिद्धिये जपे विनियोगः ध्यानं सिन्धुरवर्णं त्रिणेनं चतुर्बाहुं विनायकं पाशाङ्कुशधरं शान्तं मोदकप्रियगजाननं लम्बोदरं विशालाक्षं मूषिकवाहनं सर्वविघ्नहरं देवं वन्दे सिद्धिविनायकं कवचं मूर्धनं पातु मे देवो विनायकः गणाधिपः ललाटं गजवक्त्रश्च भ्रूमध्ये विघ्ननायकः नेत्रे पातु त्रिनेत्रश्च शूर्पकर्णः वतु श्रुति घ्राणं पातु गजाननः वक्त्रं पातु गणाधिपः जिह्वां पात सदा शूर्पी दन्तान् पातु गणाधिपः कण्ठं पातु गजाननः स्कन्धौ पायात् गणेश्वरः हृदयं पातु विघ्नेशः कुक्षिं पातु गणाधिपः पृष्ठं मे पातु विघ्नेशः कटिं पातु गणाधिपः गृहे क्षेत्रे वनान्ते च पायाद् विघ्नहरः प्रभुः जङ्घे पातु गणेशो व्यात् जानुनी विघ्ननायकः गुल्फो पायात् गजाननः पादौ मे लम्बोदरः सर्वाङ्गं मे सदा पायाद् विघ्नराजो गणाधिपः यत्र यत्र स्मृतः देवो विघ्नेशस्तत्र सिद्धिदः विशेषस्तुति नमस्ते सिद्धविनायक नमस्ते विघ्ननायक नमस्ते मूषिकाधीश नमस्ते सिन्दूरवर्णक नमस्ते सर्वलोकानां पावक प्रियपात्रक नमस्ते भक्तवत्सल नमस्ते कामदायक एकदंत महाकाय सर्वविघ्नविनाशन प्रसन्नो भव मे नित्यं भक्तानां सर्वसिद्धिदः रक्षण प्रार्थना राजद्वारे सभामध्ये युद्धे रिपुसङ्कटे भयङ्करे महाघोरे सङ्कटे विघ्ननायकः त्वत्स्मरणेन देवेश विघ्नायान्ति न संशयः सर्वत्र जयमाप्नोति गणेशस्य प्रसादतः फलश्रुति यः पठेत् कवचं दिव्यं भक्तियुक्तो निरन्तरं सर्वविघ्नविनिर्मुक्तः सुखं भोगान् समश्नुते विद्यार्थी लभते विद्यां व्यापारी लभते धनं कन्यालाभं च विन्द्यत् साधकः परमं पदं गृहस्थो लभते सौख्यं गृहे शान्तर्विराजते सन्तानं लभते भक्तः रोगी रोगविवर्जितः राजकार्यविजयः स्याद् युद्धे रिपुविनाशनं गर्भिण्याः शिशुरक्षा स्यात् सत्यं सत्यं न संशयः इदं कवचमष्टोपरवारं पठेत् नरः तस्य कृते सिद्धिदं स्यात् सर्वत्र विजयो भवेत् ॐ अस्य श्रीविनायक महारक्षक कवचस्य नारद ऋषिः अनुष्टुप् छन्दः श्रीविनायकः देवता ह्रौं बीजं ह्रीं शक्तिः क्लौं कीलकं मम सर्वविघ्नोपशान्तये सर्वसौख्यप्राप्तये सर्वसिद्ध्यै जपे विनियोगः ध्यानं बालचन्द्रं महाकायं गजवक्त्रं चतुर्भुजं पाशाङ्कुशधरं शान्तं मोदकप्रियशोभितं सिन्दूरवर्णं त्रिनयनं लम्बोदरगणाधिपं मूषिकवाहनं देवं वन्दे सिद्धिविनायकं कवचं शीर्षभागो मूर्ध्नि पातु गणाध्यक्षो ललाटे गजशेखरः भ्रूमध्ये विघ्नराजश्च नेत्रे पाया त्रिलोचनः श्रवणनासिकावमुखं कर्णौ मे शूर्पकर्णश्च नासां पायाद् गजाननः मुखं पायाच्च विघ्नेशो दन्तान् पायाद् विनायकः जिह्वां पायाद् गजाननः कण्ठं पायाद् गणेश्वरः भुजौ पायाद् गजाध्यक्षो करौ पायाद् गणाधिपः हृदयं पायाद् विघ्नेशः स्तनौ पायाद् गणाधिपः उदरं पायाद् गजाननः नाभिं पायाद् गणाधिपः कटिं पायाद् गजाननः पृष्ठं पायाद् गणेश्वरः जङ्घे पायाद् गजाननः जानुनी विघ्ननायकः पादौ पायाद् गजाननः पादौ पायाच्च लम्बकः नखान् पायाद् गजाध्यक्षः सर्वाङ्गं विघ्ननायकः अन्तरिक्षवदिक्पालरक्षा पूर्वे पातु महावीर्यो दक्षिणे विघ्ननायकः पश्चिमे पायाद् गजाननः उत्तरस्यां गणाधिपः ऊर्ध्वे पायाच्च गजाननः अधोऽपि विघ्ननायकः सर्वतो मम देहेऽस्मिन् रक्षामि सिद्धिविनायकः गणेशस्तुति गजाननं भूतगणादिसेवितं कपित्थजम्बुफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् महाफलश्रुति यः पठेत् कवचं भक्त्या विघ्नेशस्य प्रपञ्चितं तस्य सर्वाणि कार्याणि सिद्ध्यन्ति नात्र संशयः विद्यार्थी लभते विद्यां व्यापारी लभते धनं भक्तो लभते सौख्यं च साधकः परमं पदं राजकार्य विजयः स्यात् शत्रो नशन्ति तत्क्षणात् गर्भिण्याः शिशुरक्षा स्यात् रोगिणां रोगनाशनम् दारलाभं धनं सौख्यं सन्तानं दीर्घमायुषं सर्वत्र विजयमाप्नोति गणेशस्य प्रसादता